येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनिये नमः। शिरोत्तरार्हन्ते चणैर्गुण्यैर्महर्षिभिर्हरिदिवं तुष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। गतकक्षायाम् अस्माभिः एजेः खष इति सूत्रं दृष्टम्, तत्सूत्र प्रपंचभूतम् उदाहरणं दृष्टम्, अपि च प्रसंगात् अरुर्द्विषदजन्तस्य मुम् इति सूत्रं व्याख्यातं, जनमेजयः इति रूपं साधितं। ततः वातशुने तिलशर्देषु अजधे तुदजहातिभ्यः खष उपसंज्ञानम् इति वार्तिके एकम् उदाहरणं दृष्टं वातमजा मृगाः इति। इदानीं द्वितीयम् उदाहरणं द्रष्टव्यं वर्तते। तत् किम् इत्युक्ते शुनिन्धयः इति। श्वन् इति शब्दः नकारान्तः, तस्मात् ऋन्नेभ्यो ङीप् इति सूत्रेण स्त्रीत्वविवक्षायां ङीप् प्रत्ययः भवति। ततः इ इति अवशिष्यते अनुबन्धलोपे, श्वन् इ इति जाते। श्वन् इति शब्दस्य भसंज्ञा भवति, अतः श्वयो मघो नाम तद्धिते इत्यनेन सम्प्रसारणे, सम्प्रसारणाच्च इत्यनेन पूर्वरूपे शुनी इति रूपम्। इदानीं शुनिन् धमते, शुनिन् धयति इति विग्रहे शुनि इति उपपदे धेट् धातोः खष् प्रत्ययः वार्तिकेन, वातशुनि तिलशर्देषु अजधेट् तुदजहातिभ्यः खष उपसंख्यानम् इति वार्तिकेन। खषि शुनि धे खष्, शुनिङस् धे खष्, खष् षकारस्य हलन्त्यं खकारस्य लशक तद्धिते अ इति अवशिष्यते। शुनि ङस् धे अ उपपदमतिङ् इत्यनेन समासः सुपो धातुप्रातिपदिकयोः इत्यनेन सुपः लुक्, शुनि धे अ इति जाते। अयं खष् षित्, षित्वात् तस्य तिंशित् सारुधातुकम् इत्यनेन सारुधातुकसंज्ञा। अयम् अदादिगणे, अयं वादिगणे पठितः धातुः धेट् पाने इति, अतः कर्तृषप् इत्यनेन शब्विकरणप्रत्ययः। शुनि धे अ अ यचोयवायावः इति अयादेशः, धय अ अ धय अ अतो गुणेति पररूपं। शुनि धय इति स्थिते अत्र एकं वा सूत्रं खित्यनव्ययस्य इति। खिति अनव्ययस्य इति पदच्छेदः। खिति इति सप्तमी विभक्ति एकवचनम्, अनव्ययस्य इति षष्ठी विभक्ति एकवचनम्। खु इत्यस्य सः खित् तस्मिन् खिति इति विग्रहः। न अव्ययम् अनव्ययं तस्य अनव्ययस्य। अलु उत्तरपदे इति अधिकार, उत्तरपदाधिकारे इदं सूत्रं वर्तते। इको ह्रस्वोऽन्यो गालवस्य इति सूत्रात् ह्रस्वः इति अनुवर्तते। ह्रस्व इति शब्दश्रवणात् अचश्च इति परिभाषया अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते। खिति इति उत्तरपदे इत्यस्य विशेषणं, विशेषणत्वात् तदन्तविधिः। खिदन्ते उत्तरपदे परे अनव्ययस्य पूर्वपदस्य ह्रस्वः स्यात् इति अस्य सूत्रस्य अर्थः। किं जातं? शुनि धय इति आसीत्, इदानीम् अनेन सूत्रेण ह्रस्वः शुनि धय इति जातम्। इदानीम् अरुर्द्विषदजन्तस्य मुम्, अरुषः द्विषतः अजन्तस्य, मुमागमः स्यात् खिदन्ते उत्तरपदे परे, न तु अव्ययस्य इति मुमागमः। शुनिन् शुनिं धय, अनुस्वारः परसवर्णः, शुनिन् धयः इति रूपं सिद्ध्यति। एवं तिलन्तुदः, अत्र तिलं
तुदति तुद व्यथने इति धातुः तिलं तुदति इति तिलं तुदः तिलंगस् तुद खश् खश् आयते अवशिष्यते शित् तुद धातुः तुदादिगणे वर्तते अतः कर्तृषप् इत्यनेन षड्विकरणप्रत्ययः यः प्राप्तः तद् अपवादतया तस्य स्थाने तुदादिभ्यश्चः इत्यनेन श इति विकरणप्रत्ययः भवति एवञ्च उपवदस्मासे सुप्लुकि तिल तुद् अ आ इति जाते प्रथमः यः तुद् अ इत्यत्र अ इति शब्दः श्रूयते सः केवलं षित् न तु पित् अतः अपित्सः अतः अपित्सारुधातुकं ङिद्वत् स्यात् सारुधातुकमपित् अपित्सारुधातुकं ङिद्वत् स्यात् इत्यनेन तस्य ङित्वे पुगन्तलघुपथस्य च इत्यनेन तुद् इत्यत्र उकारस्य प्राप्तः यः लघुपथगुणः सः ङिति च इत्यनेन निषिध्यते एवञ्च तिल तुद अतो गुणे इति पररूप तिल तुद इति जाते अरुद्विषदजन्तस्य मुम् इत्यनेन मुमागमे तिलन्तुदः इति रूपं सिद्ध्यति एवमेव शर्धञ्जहाः माषाः इति शर्धं जहति इति विग्रहः शर्धः नाम अपानशब्दः उच्यते तं जहति त्यजति इत्यर्थः ओहात्यागे इति धातुः शर्धङस् ओहाक् हा इति अवशिष्यते शर्धङस् हा खश् इदानीं खश् षित् खित् च अ इति अवशिष्यते तस्य षित्वात् सार्वधातुकसंज्ञा कर्तृषप् इति षप् प्रत्ययः प्राप्तः ओहत्यागे इति धातुः अदादिगणे पठितः इति कृत्वा अदिप्रभृतिभ्यः शपः कर्तृषप् इति विकरणप्रत्ययः यः प्राप्तः आसीत् तस्य अदिप्रभृतिभ्यः शपः इत्यनेन लुक् भवति एवञ्च किं जातं मया किञ्चित् अन्यथा उक्तम् अयम् अदादिगणे नास्ति जुहोत्यादिगणे वर्तते शर्धं जहाति इति विग्रहे शर्ध इति उपपदे वहाक्त्यागे इति धातोः जुहोत्यादिगणे पठितस्य खष् प्रत्यये उपोदसमासे सुग्लुकि शर्ध हा अ इदानीं कर्तरिषप् इति शब्विकरणप्रत्ययः श्लौ इत्यनेन तस्य द्वित्वं हा हा अ इति जातं शर्ध हा हा अ पूर्वभ्यासः हलादिशेषः ह्रस्वः कुहोश्चुः अभ्यासे चर्चा शर्ध ज हा अ इदानीम् आतोलोपेटि च अजाद्योः क्रीडोः प्रयोः आतोलोपस्य खश् इति अयं षित् सार्वधातुकः किन्तु न पित् अपित् अतः सार्वधातुकम् अपित् अपित् सार्वधातुकं ङित्वत् स्यात् इत्यनेन तस्य ङित्वे तस्य अजादित्वात् आतोलोपेट् च इत्यनेन आलोपः भवति एवञ्च शर्ध जः अरुद्विषदजन्तस्य मुम् इति सूत्रेण शर्ध इत्यस्य मुमागमे शर्धञ्जः प्रातिपदिक प्रक्रियादशायां नाम सुबन्तप्रक्रियायां शर्धञ्जहाः माषाः इति खित्यनव्ययस्य खिदन्ते परे पूर्वपदस्य ह्रस्वः स्यात् ततः मुम् शुनिन्धयः तिलन्तुदः शर्धञ्जहाः माषाः शर्धः अपानशब्दः तं जहति इति विग्रहः जहातिः अन्तर्भावितण्यर्थः अत्र कश्चन विचारः शर्धं जहति इति उच्यते जहति इत्यस्य हापयति इत्यर्थः अन्तर्भावितण्यर्थः नाम यद्यपि जहाति इत्यत्र ओहात्यागे इति शुद्धः धातुः किन्तु निच् भवति चेत् यः अर्थः सः अर्थः इदानीं शुद्धे धातुः भवति तथा चेत् शर्धं हापयति त्याजयति इति अर्थः फलति शर्धम् अपानशब्दं त्याजयति माषः माषाः त्याजयन्ति इति अर्थः भवतु जहातिः अन्तर्भावितण्यर्थः इति अग्रे
सूत्रमस्ति नासिकास्तनयोर्ध्वात् हेतोः इति। नासिकास्तनयोः ध्वात् हेतोः इति पदच्छेदः। द्विपदम् इदं सूत्रम्। नासिकास्तनयोः इति सप्तमी विभक्तिद्वचनम्, ध्वाधेतोः इति पञ्चम्यर्थे षष्ठी विभक्तिद्वचनम्। ध्वाधेढ्यां इति वक्तव्यम् आसीत्, किन्तु ध्वाधेतोः इति सूत्रं प्रणीतम्। नासिका च स्तनञ्च, नासिकास्तने तयोः नासिकास्तनयोः, कर्मण्यण इति सूत्रात् कर्मणीति अनुवर्तते, सुपीति अधिकृतम्। धमाश्च धेट्च धमाधेटौ तयोः धमाधेटौः इत्र इत्र योगद्वन्द्वः। अत्र एकं वार्तिकमस्ति, स्तने धेटे नासिकायां धमश्चेति वाच्यम्। स्तने उपपदे धेटः, नासिकायां उपपदे धमाधातोः, किं भवति? खश् प्रत्ययः भवति इति वक्तव्यम्। यथासङ्ख्यं नास्ति इति कृत्वा इदं वार्तिकम् आरब्धम्। एवं स्तनं धयति इति लौकिकविग्रहवाक्ये सूत्रार्थः वर्णनीयः। स्तने उपपद स्तने स्तनशब्दे कर्मण्युपपदे धेट्धातोः खश् प्रत्ययः, नासिकशब्दे कर्मण्युपपदे धमाधातोश्च खष् प्रत्ययः भवति इति अस्य सूत्रस्य अर्थः। वार्तिकं मिलित्वा अर्थवर्णनं कृतम्। स्तनं धयति पिबतीत्यर्थः। स्तनं धयति इति लौकिकविग्रहवाक्ये स्तन नस् धे खष् उपपदमति सुपो धातु प्रातिपदिकयोः इति सुब्लुकि। खष् अनुबन्धलोपे आ अयं सार्वधातुकः, कर्तर्षप् इति षप् विकरणप्रत्ययः भवति। एचोयवायावः इत्यनेन अयादेशः। स्तन धै अ अ स्तन धय अ अतो गुणेति प्ररूपं स्तन धय इति जाते। इदानीम् अरुर्द्विषदजन्तस्य मुम् अजन्तः शब्दः अयं पूर्वपदे वर्तते स्तन इति, अतः तत्र मुमागमः। मुं मित् मित्वात् अन्त्यादचः परः भवति, मिदचुन्त्यात् परः। स्तनं धय। इदानीं मोनुस्वारः इति अनुस्वारः परसवर्णश्च भवति, स्तनं धयः। एवमेव स्तनं धयी, यतोहि धेट् पाने इति अयं धातुः टित् वर्तते, अतः टिड्डाणै इति सूत्रेण टित्वात् ङीपि बसंज्ञायं सेति चेति रूपे स्तनं धयी इति। यद्यपि अत्र मतभेदः अस्ति इति उक्तं, तत्पूर्वं व्याख्यातञ्च वर्तते, धेटः टित्वात् स्तनं धयी इति। यद्यपि टित्वं द्विधा एव भवति इति उक्तं, प्रातिपदिकं प्रत्ययश्च इति, धातोः टित्वं न स्वीक्रियते। भवतु, तत्पूर्वमुक्तं नासिकं धमः, नासिकं नासिकां धमते इति विग्रहः। किं नासिकां धमते इति नासिकं धमः। नासिका इति उपपदे धमा शब्दाग्निसंयोगयोः इति धातोः खष् प्रत्ययः भवति। नासिका नस् धमा खष् इति उपपदसमासः सुपोधातु इति सुब्लुक्। नासिका धमा खष् अनुबन्धलोपे आ। धमा इति अयं धातुः भ्वादिगणे वर्तते, अतः कर्तृषप् इत्यनेन शब्विकरणप्रत्ययः भवति। शब्विकरणप्रत्यये प्राप्त शप् अयं पित्, पिशत्वात् अयं सार्वधातुकः। पाघ्राध्माधेड् पाघ्राध्मास्तां नादान् दृश्यति सत् सदशदां शदसदां पिबजिग्रद्धमतिष्ठम धमतिष्ठमनेच्छपश्यच्च दोषीयसीदाः इति एकं सूत्रमस्ति। तेन शिति परे धमा इत्यस्य धम इति आदेशः भवति, सः अनेकाल् अनेकाल्पात् धमा इत्यस्य सम्पूर्णस्य स्थाने भवति। किं जातं? नासिका धमा आ।
नासिकाद्धमा। इदानीं नासिका इत्यत्र खित्यनव्यस्य इति एकं सूत्रं पूर्वम् आगतं। खिदन्ते परे धम इति खिदन्तं, खिदन्ते उत्तरपदे परे पूर्वपदस्य ह्रस्वस्य, नासिका इति शब्दस्य ह्रस्वः नाम आकारस्य, ह्रस्वे नासिका धम अरुर्द्विषदजन्तस्य मुम् इत्यनेन मुमागमः नासिकन्धमः नासिकन्धयः इति नासिकन्धयः। नासिकायां धमश्च इत्यनेन नासिकायाम् उपपदे धमा धातोः खष् चकारात् धेट धातोः अपि खष् प्रत्ययः भवति इत्यर्थः। अतः नासिकन्धयः इति उदाहृतम्। अतः किं वक्तव्यं सूत्रार्थः इत्युक्ते, स्तने शब्दे उपपदे कर्मणि धेटः खष् नासिका शब्दे कर्मणि उपपदे धमादातोः खष् धेटदातोश्च खष् प्रत्ययः भवति इति वक्तव्यं भवतु। अग्रे नाडीमुष्ट्योश्च इति एकं सूत्रम्। नाडी च मुष्टिश्च, नाडी मुष्टि तयोः नाडीमुष्ट्योः सप्तमविभक्तिद्विवचनं च इति अव्ययम्। नाडीमुष्ट्योः कर्मण्येण इति सूत्रात् कर्मणि इति अनुवर्तते, द्विवचनात्तया उपनिणमय्या अनुवर्तते। नाडीमुष्ट्योः कर्मणोः उपपदयोः तत्रोपदं सप्तमिस्थम् इति परिभाषा उपतिष्ठते। नासिकास्तनयोर्ध्वधेटोः इति सूत्रात् धमाधेटोः इति अनुवर्तते। नाडीमुष्ट्योश्च कर्मणोः उपपदयोः धमाधेटोः खष् स्यात् इति अस्य सूत्रस्य अर्थः फलति। एजेः खष् इति सूत्रात् खष् इति अनुवर्तते। अत्र एकं वार्तिकम् इदानीं सन्देहः भवति, नाडीशब्दे उपपदे धमादातोः खष्, मुष्टिशब्दे उपपदे धेट् धातोः खष् प्रत्ययः भवति वा इति। एवम् अतः एव वार्तिकमारब्धं, यथासङ्ख्यं नेष्यते। नाडीशब्दे उपपदे धमादातोः खष् इति एवं नास्ति, नाडीशब्दे उपपदे धेट् धातोः अपि खष् भवति, मुष्टिशब्दे उपपदे धमाधातोरपि खष् भवति। एवञ्च नाडीशब्दे उपपदे धमादातोः धेट् धातोश्च खष्, मुष्टिशब्दे उपपदे धमादातोः धेट् धातोश्च खष् प्रत्ययः भवति इति। नाडिं धमः नाडिं धमते इति विग्रहे, नाडिं धमते इति विग्रहे किं भवति, नाडी इति शब्दे उपपदे कर्मणि उपपदे धमा शब्दस् धातोः खष् पूर्वोत्प्रक्रिया, नाडी धमा खष्, नाडी नस् धमा खष् उपपदमतिं सुपोधातुप्रातिपदिकयोः, नाडी धमा खष् अनुबन्धलोपे अ, नाडी धमा अ, नाडी धम अ, नाडी धम शप् अ, नाडी धम अ अ अतोगुणे नाडीधम। इदानीं खित्यनव्यस्य इति नाडीशब्दस्य ह्रस्वः नाडी इति जातम्। अरुर्द्विषदजन्तस्य मुम् इति सूत्रेण मुमागमः अनुस्वारः परसवर्णः नाडिं धमः। एवं नाडीं धयते धयति, नाडीं धयति इति नाडिं धयः, अत्रापि तथैव समासादिकं पूर्वोदेव पुनः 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 तद्वक्तव्यस्य आवश्यकता नास्ति इति मन्ये। नाडी धेट् नाडी धे खष् धे अ शप् नाडी धे अ अ नाडी धय अ अ नाडी धय अ अतो नाडी धय खित्यनव्यस्य नाडी धय अरुर्द्विषदजन्तस्य नाडिं धयः। एवमेव मुष्टिन्धमः मुष्टिन्धयः इति। इदानीं किं जातं, नाडीमुष्ट्योः उपपदयोः कर्मणोः एतयोः धातोः खष् इति उक्तम्। इदानीम् इतोपि केचन शब्दास्सन्ति, तेषु कर्मसु उपपदेषु अपि एतयोः धातोः ख
खष् प्रत्ययः वक्तव्यः इति वार्तिकम् आरभ्यते तथा हि वार्तिकमाः घटे खारे खरेषु उपसंख्यानम् इति घटे च खारी च खरी च घटे खारे खर्यः तासु घटे खारे खरीषु एतेषु उपपदेषु धमाधेटोः खष् प्रत्ययः भवति एकम् उदाहरणम् अहं साधयामि तथैव अन्ययोः अवशिष्टयोः द्वयोरपि उदाहरणं भवति घटिं धमते घटे नस् धमा उपपदमते सुपोधातु प्रातिपदिकयोः घटे धमा खष् अनुबन्धलोपे आ कर्तरिषप् घटे धमा शप् आ शप् षित् पाग्राद्माध्ये पाग्राद्मास्तां नादां दृशर्ति सर्ति सदसदां पिबजिग्रदमतिष्ठ मनेच्छ पश्यच्च दौशीयसिदाः इति सूत्रेण धम इति आदेशः घटि धम अ अतो गुणे इति पररूपं पुनः अतो गुणे इति पररूपं घटि इत्यत्र ह्रस्वः कित्यन व्यस्यते ह्रस्वः अरुर्द्विशदजन्तस्य मुमित्यनेन मुमागमः घटिन्धमः एवमेव घटिन्धयः इति अग्रे खारिन्धमः खारिन्धयः खरिन्धमः खरिन्धमः खरिन्धयः इति खारि इत्यनेन परिमाणविशेषः उच्यते खरि इति इत्यनेन गर्दभी स्वीक्रियते एतत्तु मूले एव वर्तते तथा हि मूलं घटे खारि खरिषु उपसंख्यानं घटिन्धमः घटिन्धयः इत्यादि खारि परिमाणविशेषः खरि गर्दभी इति अग्रे उदेकूले रुजिवहोः इति सूत्रम् उदि उत् इति शब्दस्य पञ्चम्यर्थे सप्तमी उदि कूले सप्तमी विभक्ति एकवचनं रुजिवहोः षष्ठी विभक्ति द्विवचनं पञ्चम्यर्थे षष्ठी रुजिश्च वट्च रुजिवहौ तयोः रुजिवहोः यद्यपि रुजिवड्भ्याम् इति वक्तव्यम् आसीत् भवतु एवम् उत्पूर्वात् उदि इति पञ्चम्यर्थे सप्तमी इति उक्तं मया अतः तस्मादित्युत्तरस्य इति दिग्योगलक्षणा पञ्चमी इति वक्तव्यं तत्र अतः उत्पूर्वाभ्यां रुजिवहिभ्यां कूले कर्मणि उपपदे कूले शब्दे कर्मणि उपपदे खष् स्यात् एतयोः द्वयोः धातोः खष् प्रत्ययः भवति कूलम् उद्रुजते अत्र रुजोभङ्गे इति धातुः स्वीक्रियते रुजोभङ्गे इति धातुः तुदादौ वर्तते सः धातुः स्वीक्रियते वः धातुः वः प्रापणे इति धातुः प्रसिद्धः एव वादिगणे पठितः सः स्वीक्रियते कूलम् कूलम् उद्रुजते कूलम् अयं सकर्मकः कूलम् उद्रुजते इति कूल नस् उद्रुज् खष् खष् षित् सार्वधातुकः कर्तरिषप् इति प्राप्तः अयं तुदादिगणे अस्ति इति कृत्वा तुदादिभ्यश्चः इत्यनेन शविकरणप्रत्ययः प्राप्नोति तुद् श श तुद् आ तुद आ अतो गुणे इति पररूप तुद कूल उपपदसमासः सुबोधातु इति सुप्लुक् कूल उद्रुज कूल उद्रुज इदानीम् अरुर्द्विष इत्यनेन मुमागमः कूलम् अनुस्वारः परसवर्णः कूलम् उद्रुजः पश्यतु उत्पूर्वाभ्यां सूत्रार्थः कः वर्तते उत्पूर्वाभ्यां रुजिवहिभ्यां कूले कर्मणि उपपदे खष् स्यात् कूलमुद्रुजः कूलमुद्वहः एवमेव कूलमुद्वहः इति अग्रे वहाभ्रे लिहः
इति पदच्छेदः द्विपदं सूत्रं वहाभ्रे इति सप्तमी विभक्ति एकवचनं लिहः इति पञ्चमी विभक्ति एकवचनं वहश्च अभ्रञ्च वहाभ्रं तस्मिन् वहाभ्रे इत्र इत्र योगद्वन्द्वः वहः नाम स्कन्धः अभ्रं नाम ज्ञायते अभ्रं मेघो वारिवाहः इति अमरः वर्तते वहः स्कन्धः तं वहं लेढी लिह आस्वादन इति धातुः अदादिगणे पठितः वहं लेढी आस्वादयति इति वहं लिहः गौः गौः किं करोति एवं करोति वह नस् लिह खश् वहाभ्रे लिहः इति सूत्रेण खश् अनुबन्धलोपे आ अयं धातुः अदादिगणे अस्ति कर्तरिषप्यति शब्विकरणप्रत्ययः प्राप्तः अदिप्रवृत्तिभ्यः शपः इति सूत्रेण शपः लुक् भवति एवञ्च किं जातं वह लिह् अ इति जातं वह लिह अयं खिदन् अत्र खिदन्त उत्तरपदमस्ति अतः अरुर्द्विषदजन्तस्य मुम् इत्यनेन मुमागमः भवति अनुस्वारः परसवर्णश्च भवति वहं लिहः गौः अदादित्वात् शपः लुक् खषः ङित्वा न गुणः लिह् इत्यत्र खष् इति अयं खष् षित् किन्तु पित् न अपित् अतः अपित् सारधात्वं ङित्वत् स्यात् इत्यनेन तस्य ङित्वे पुगन्त इति प्राप्तः लघुपदगुणः ङिति च इति सूत्रेण निषिध्यते एवमेव अभ्रं लिहः वायुः अभ्रं लेढी इति अभ्रं लिहः अत्र ज्ञायते अभ्र लिह् खष् पूर्वदेव प्रक्रिया अतादिगणे एव वर्तते अयं धातुः अभ्र लिह अभ्र लिहम् अभ्रं लिह अभ्रं लिहः अग्रे परिमाणे पचः इति सूत्रम् परिमाण इति शब्देन अत्र प्रस्थादिपरिमाणवाचकाः शब्दाः स्वीक्रियन्ते तादृशपरिमाणवाचके शब्दे उपपदे कर्मणि परिमाणवाचके कर्मणि शब्दे उपपदे पच धातोः खष् प्रत्ययः भवति परिमाणे सप्तमी पचः इति पञ्चमी विभक्ति एकवचनम् इति सूत्रार्थः परिमाणे कर्मण्युपपदे पचः खष् स्यात् इति प्रस्थं पचति प्रस्थं पचति प्रस्थपरिमाणं पचति इति विग्रहे प्रस्थ इति उपपदे प्रस्थ नस् पच् द्वपचष्पाके वादिगणे पठितः अयं धातुः खष् प्रत्ययः प्रस्थ नष् पच् खष् उपपदमिति सुपो धातु इति सुब्लुक् प्रस्थ पच् अ कर्तरिषप् अनुबन्धलोपः प्रस्थ पच् अ अ प्रस्थ पच् पच अ अतो गुणे प्रस्थपच अरुर्द्विषदजन्तस्य मुमित्तेन मुमागमः अनुस्वारः परसवर्णः प्रस्थं पचः स्त्रीलिङ्गे प्रस्थं पच स्थाली स्थाली खलु प्रस्थपरिमाणं पचति एवं खारिं पचः कटाहः खारी इत्यपि परिमाणविशेषः खारीं पचति खारी इति दीर्घ स्त्रीलिङ्गे वर्तते खारी पच् खष् खारी पच् अ कित्यनव्यस्येति रस्वः खारी पच् अ अ खारी पच अरुर्द्विष इत्यनेन उमागमः कित्यनव्यस्य इत्यनेन खारी इत्यत्र रस्वः खारि उमागमे अनुस्वारः परसवर्णः खारिं पचः कटाः अग्रे मितनखे च परिमाणे पचः इति अनुवर्तते मितनखे च परिमाणे पचः इति सूत्रात् पचः इति अनुवर्तते मितनखे च मितञ्च नखञ्च
मितानखम तस्मिन् मितानखे मितानखे च मिता शब्दे उपपदे नख शब्दे उपपदे मिता शब्दे उपपदे नख शब्दे उपपदे पच धातोः खश् इति प्रत्ययः भवति कर्तरि सः कृत्सम्यकः भवति इति अस्य सूत्रस्य अर्थः मितं पचति यास मितं अत्र अपरिमाणार्थ आरम्भः अपरिमाणार्थम् इदम् आरभ्यते इति मितनखे च कर्मण्युपपदे पचेः खष् इति किं जातं मितं पचति ब्राह्मणि यासा ब्राह्मणि सा मितं पचा पूर्वदेव प्रक्रिया एवं नखं पचति नख नखं पचा यवागुः यवागुं एवं नखेन पश्यति नखं पचा यवागुः पचिरत्र तापवाचि नखं पचा इत्यत्र तापवाचि कियत् तप्तम् इति नखेन पश्यति यवागुः कियती तप्ता इति नखं पचा यवागुः पचिरत्र तापवाचि अग्रे सूत्रं विध्वरुषोस्तुदः इति विध्वरुषोस्तुदः इत्यत्र विधुश्च विध्वरुषोः तुदः इति पदच्छेदः द्विपदं सूत्रं विधुश्च अरुश्च तयोः विध्वरुषोः कर्मण्येन इति सूत्रात् कर्मणि इति अनुवर्तते द्विवचने विपरिणम्यते विध्वरुषोः कर्मणोः उपपदयोः तुदः पञ्चमी विभक्ते एकवचनम् एजे खष् इति सूत्रात् खष् इति अनुवर्तते विध्वरुषोः कर्मणोः उपपदयोः तुदः खष् स्यात् इति तुदव्यथने इति धातुः अयं तुदादिः विधुः नाम चन्द्रः तं तुदति विधुं चन्द्रं तुदति इति लौकिकविग्रहवाक्यं विधु नस् तुद् खष् उपवदमति सुपोधातु प्रातिपदिकयोः इति सुप्लोकं विधु तुद् आ कर्तृषप् तुदादिभ्यः शः श अयं षित् न तु पित् अपित् अतः अपित् सार्वधातुकं यद्वत् स्यात् सार्वधातुकम् अपित् इति सूत्रेण ङित् अतः ङिति च इति प्राप्ति च इत्यनेन सा पुगन्तलघुपदस्य च इति प्राप्तः गुणः निषिध्यते किं जातं विधु तुद अरुर्द्विष इत्यनेन मुमागमः अनुस्वारः परसवर्णः विधुं तुदः मुमि कृते संयोगान्तस्य लोपः अरुन्तुदः अरुस् शब्दे अरुः तुदति अरुः मर्म इति उच्यते नपुंसकलिङ्गे अस्ति अरुस् शब्दः अरुः तुदति इति विग्रहे अरुस् अरुष् नस् अरुस् नस् तुद् खष् पूर्वदेव प्रक्रिया अरुस् इति अस्ति इदानीम् अरुर्द्विषदजन्तस्य मुम् अरु यद्यपि अयम् अजन्तः न अत्र विशेषः अस्ति अयम् अजन्तः न अतः अरुर्द्विषदजन्तस्य मुम् इति सूत्रे अरुष् इति उक्तम् अरुष् शब्दः अत्र विवक्षितः तस्य मुमागमः मुं मित् मित्त्वात् अन्त्यादचः परः भवति अरु उकारात् परे भवति अरुंस् इति जातम् इदानीं संयोगान्तस्य लोपः इत्यनेन सकारस्य लोपः अरुं तुदा अनुस्वारः परसवर्णः अरुं तुदः इति रूपं सिद्ध्यते अग्रे सूत्रम् असूर्यललाटयोः दृशितपोः इति असूर्यललाटयोः सप्तमी विभक्तिद्विवचनं दृशितपोः इति षष्ठी विभक्तिद्विवचनं पञ्चम्यर्थे अत्र षष्ठी विभक्तिः विहिता वर्तते असूर्यश्च ललाटश्च असूर्यललाटौ त्रयोः
तयोः असूर्यल्लाटयोः एतयोः कर्मणोः उपपदयोः द्रष्टब्भ्याम् द्रषितभ्याम् धातुभ्याम् खश् प्रत्ययः विधीयते। अत्र सूर्यं न पश्यन्ति इति लौकिकविग्रहवाक्यं, यद्यपि नित्यसमासः भवतु, एतद्विषये पूर्वमपि उक्तं पुनः कालान्तरे वक्ष्यते। सूर्यं न पश्यन्ति राजदाराः, अतः ताः ते सूर्यं पश्याः। सूर्यं न पश्यन्ति असमर्थसमासः इति उच्यते। असूर्यं पश्या इति उदाहरणं, विग्रहं तु सूर्यं न पश्यन्ति, उदाहरणम् असूर्यं पश्य। नञः दृशरूपक्रियायामन्वयः, सूर्यं न पश्यन्ति, नञः क्रियायामन्वयः उच्यते, दृशधातौ अन्वयः उच्यते। दृशधातौ अन्वयश्चेत् असूर्य इति नञ सूर्यशब्दात् पूर्वम् अ नञ् कथं श्रूयते? अतः अत्र सामर्थ्याभावः, सामर्थ्यं नास्ति, समासः समर्थः पदविधिः, समासः सर्वदा सामर्थ्यमस्ति चेदेव भवति। एकार्थीभावसामर्थ्यम् अस्माभिः वैयाकरणैः अङ्गीकृतमस्ति, तत् सामर्थ्ये सत्त्वे सामर्थ्ये सति एव समासः भवति। अत्र नञः सूर्यशब्देन सह सामर्थ्यं नास्ति, तर्हि कथं समासः इति चेत् तदेव उच्यते, तदेव उच्यते वक्षते असूर्यम् इति असमर्थसमासः इति, नञः सूर्यशब्देन अन्वयः नास्ति, अतः सामर्थ्याभावात् अत्र असूर्यम् इति असमर्थसमासः। दृशिना नञः सम्बन्धात् सूर्यं न पश्यन्ति इति उच्यते, अतः असमर्थः अयं समासः। असूर्यम् असूर्य द्रश् खश् दृशधातोः खश् प्रत्ययः असूर्यशब्दे उपपदे, कर्तरिषप् अयमदादि अयं वादिगणे वर्तते, अतः पाग्राद्मास्तां नाद्रान् नादान् दृशत्य सर्तिशस्दाम् इत्यादिसूत्रेण पश्य इति आदेशः, असूर्य नस् पश्य अतो गुणे अतो गुणे उपपदसमासः सुपोधातु इति सुब्लुक् असूर्य पश्य मुमागमः असूर्यं पश्य अनुस्वरः प्रसवणः असूर्यं पश्याः राजदाराः अपरिहार्यं सूर्यमपि राजदाराः न पश्यन्ति इत्यर्थः। तत्र राणीनां वासस्थानम् एवं भवति, तत्र याः सख्यः ताः एवं भवन्ति, अपरिहार्यसूर्यमपि ताः न पश्यन्ति इति। ललाटं तपः सूर्यः, ललाटं तपति, ललाटं तपति इति ललाटं तपति इति विग्रहः। ललाट नस् तप खश् उपपदमतिं सुपोधातुप्रातिपदिकयोः कर्तरिषप् अतो गुणेति पररूप। ललाट अरुर्द्विषति मुमागमः अनुस्वारः परसवर्णः, ललाटं तपः सूर्यः। सूर्यं पश्यतः ललाटस्य अवश्यं तापात् इति भावः। अग्र अत्र अद्य अत्र स्थगयामः, अग्रे अग्रिमकक्षायां पठामः। श्रोत्रारहन्ति च निर्गुण्येर्महर्षिभिरहर्तिगुं तोष्टूयमानोऽप्यगुणोद्भुर्विजयते तराम्।